इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य पश्चिमबंगालस्य अलीपुरद्वार कूचबिहार जनपदयोः नगराधारितवातीन्धन वितरण परियोजनायाः उद्घाटनम् अकरोत्। अवदच्च यत् बंगालस्य विकासः देशस्य भविष्यम् इति। बहुदलीय संसदीय प्रतिनिधिमण्डलम् आतङ्कवादस्य उन्मूलनाय भारतस्य दृढनिर्णयं विश्वनेतॄन् ज्ञापयति। भारतीय रिजर्व बैंकेन ऐषमो वित्तवर्षे भारतस्य तीव्रतया समेधमानार्थव्यवस्थायाः लक्ष्यम् अनुमानितम्। सिंगापुर ओपन बैडमिण्टन प्रतिस्पर्धायां भारतस्य सात्विक साईराज रेंकीरेड्डी चिराग शेट्टी इत्यनयोः दलं पुरुषयुगलवर्गस्य प्रागुपान्त्यचक्रे प्रविष्टम्। अपि च आईपीएल क्रिकेट स्पर्धामालिकायां निर्णायकचक्रे अर्हतायै प्रथमस्पर्धायाम् अद्य रॉयल चैलेंजर्स बेंगलुरुदलस्य सामुख्यं पंजाब किंग्स दलेन समं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य पश्चिमबंगालस्य अलीपुरद्वार जनपदस्य अलीपुरद्वार परेड ग्राउण्ड इति पथसञ्चलनोद्याने नगराधारितवातीन्धन वितरण परियोजनायाः उद्घाटनं कृतवान्। 17,100,कोटिरूप्यकाणां परियोजनायाः लाभः पश्चिमबंगालस्य अलीपुरद्वार कूचबिहार जनपदयोः जनानां कृते भविष्यति। कार्यक्रमे प्रवदन् प्रधानमन्त्रिणा उक्तं यत् भारतीयार्थव्यवस्था वातीन्धनाधारितार्थव्यवस्थायाः दिशि गच्छति। गृहेषु वातीन्धनकूपीनाम् आवश्यकता न भविष्यति। पाकशालायाम् एलपीजी वातीन्धनस्य वितरणं नालिकाभिः प्रत्यक्षतया भविष्यति। भविष्ये पर्यावरणप्रदूषणं न्यूनं भविष्यति इति प्रधानमन्त्रिणा उक्तम्। श्रीमोदी अद्य पटनायां जयप्रकाश नारायण अन्ताराष्ट्रिय विमानपत्तने नूतन टर्मिनल बिल्डिंग इत्येतस्य उद्घाटनम् अकरोत्। सममेव प्रधानमन्त्रिणा नरेन्द्रमोदिना बिहता विमानपत्तने 10,1400,कोटिरूप्यकाणां परियोजनायाः आधारशिला अपि स्थापिता। अत्रावसरे बिहारस्य राज्यपालः आरिफ मोहम्मद खानः, मुख्यमन्त्री नीतीश कुमारः, नागरविमानमन्त्री के राममोहन नायडू च उपस्थिताः आसन्। इतः पूर्वं प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् सिक्किमराज्यं सम्पूर्णं पूर्वोत्तरक्षेत्रं च भारतस्य प्रगतेः एकं देदीप्यमानाध्यायरूपेण उद्भवति। अद्य आभासीयमाध्यमेन सिक्किम एट 50 इति कार्यक्रमं सम्बोधयन् प्रधानमन्त्रिणा प्रतिपादितं यत् केन्द्रं सिक्किमस्य विकासे पूर्णतया समर्थनं करोति। सः अवदत् यत् सिक्किमराज्यं वैश्विकपर्यटनस्थलं भवितुम् अर्हति। स्वस्य समावेशि विकासकार्यक्रमस्य पुनः पुष्टिं कुर्वन् प्रधानमन्त्री अवदत् यत् 14,2000 वर्षे वयं सबका साथ सबका विकास इति उद्घोषं कृतवन्तः। सः अवदत् यत् भारतं विकसितं कर्तुं राष्ट्रस्य प्रत्येकस्य राज्यस्य क्षेत्रस्य च सन्तुलितविकासः करणीयः। 2014 में सरकार में आने के बाद मैंने कहा था सबका साथ सबका विकास। भारत को विकसित बनाने के लिए देश का संतुलित विकास बहुत जरूरी है। इसी भावना के तहत बीते दशक में हमारी सरकार नॉर्थ ईस्ट को विकास के केंद्र में लाई है। हमें एक्ट ईस्ट के संकल्प पर एक्ट फास्ट की सोच के साथ काम कर रहे हैं। श्रीमोदी अवदत् यत् भारतस्य प्रत्येकस्य राज्यस्य क्षेत्रस्य च स्वकीया विशेषता अस्ति। अतः अस्माकं सर्वकारेण पूर्वोत्तरं विकासस्य केन्द्रे आनीतम्। 50 साल पहले सिक्किम ने अपने लिए एक डेमोक्रेटिक फ्यूचर तय किया। सिक्किम के लोगों का जनमन ज्योग्राफी के साथ ही भारत की आत्मा से जुड़ने का भी था। एक भरोसा था जब सबकी आवाज सुनी जाएगी। आज मैं कह सकता हूं कि सिक्किम के एक एक परिवार का भरोसा लगातार मजबूत हुआ है और देश ने इसके परिणाम सिक्किम की प्रगति के रूप में देखे हैं। प्रधानमन्त्रिणा सिक्किमराज्ये आभासीयमाध्यमेन आधारशिला स्थापनानन्तरम् अनेकासां विकासपरियोजनानां लोकार्पणं कृतम्। परियोजनासु नीमची मण्डले 7.5 कोटिरूप्यकाणां मूल्यात्मकस्य नूतनः 500-युक्तं मण्डलीय चिकित्सालयः,
संगाचोलिंग इत्यत्र यात्रीरज्जुमार्गः च अन्तर्भवति। रक्षामन्त्रिणा राजनाथसिंहेन उक्तं यत् मेक इन इण्डिया इति राष्ट्रियसुरक्षायाम् अत्यावश्यकः घटकः अस्ति। अथ च सिन्दूराभियानावधौ आतङ्कवादं विरुध्य भारतस्य प्रभावी कार्याचरणे प्रमुखा भूमिका आसीत्। नवदिल्ल्यां CII इति वार्षिकव्यापारशिखरसम्मेलनं सम्बोधयन् श्रीसिंहः अवदत् यत् भारतेन आतङ्कवादं विरुध्य स्वस्य रणनीतिः प्रतिक्रिया च द्वयोः अपि पुनः परिकल्पना कृता, पुनः परिभाषिते च। दुनिया के अधिकांश बड़ी बड़ी कंपनियों में भारतीय ओरिजिन के लोग बड़ी संख्या में काम कर रहे हैं। जैसे जापान ने अपनी टेक्नोलॉजी और मैन्युफैक्चरिंग की एक अलग पहचान पूरी दुनिया में बनाई है, वैसे ही भारत की टेक्नोलॉजी और मैन्युफैक्चरिंग भी पूरी दुनिया में जब स्थापित होगी तो उसकी ब्रांडिंग हम इंडियन टेक्नोलॉजी द्वारा निर्मित कर सकेंगे। यानी मेक इन इंडिया के माध्यम से भारत में बनी हर चीज पर प्रीमियम होगा, जैसे कभी मेड इन जापान का होता था। रक्षामन्त्री स्पष्टं कृतवान् यत् इदानीं यदा कदापि पाकिस्तानेन सह वार्ता भविष्यति तदा केवलम् आतङ्कवादविषये पाकिस्तानाधिकृतकश्मीरविषये एव चर्चा भविष्यति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। आतङ्कवादस्य उन्मूलनाय भारतस्य दृढसमर्पणस्य प्रदर्शनरूपेण 7 बहुदलीयसंसदीयप्रतिनिधिमण्डलानि विदेशेषु आधिकारिकयात्रासु उच्चस्तरीयविमर्शेषु च संलग्नाः सन्ति। रोमनगरे भाजपेति दलस्य सांसदः रविशङ्करप्रसादस्य नेतृत्वे प्रतिनिधिमण्डलेन सीनेट् समित्याः विदेशकार्याणां रक्षासमितेः अध्यक्षया स्टेफेनिया क्राक्सी इत्यनया सह उपवेशनं विहितम्। आकाशवाण्या सह चर्चायां सर्वदलीयप्रतिनिधिमण्डलस्य सदस्यः पूर्वकेन्द्रीयमन्त्री MJ अकबरः पाकिस्तानस्य आलोचनां कृतवान्। अवदत् च यत् पाकिस्तानं निजास्तित्वम् उपस्थातुं 47-उत्तर-ऊनविंशतितमवर्षात् राज्यप्रयोजितातङ्कवादं प्रवर्धयति। They understood that the communal barbarism that was exhibited at Pahalgam required a response, and that India's response was measured, appropriate, and sent a very, very powerful message to the military state that Pakistan has become. We explained the military state in Pakistan has a vested interest in continuous conflict with India because that becomes its justification for survival. We explained the myriad circumstances which required this strong response by the Prime Minister. I explained the history of terrorism as state policy which Pakistan has been using. अद्य पनामादेशे सर्वदलीयप्रतिनिधिमण्डलस्य नेतृत्वं कुर्वन् कांग्रेस दलस्य सांसदः शशि थरूरः आतङ्कवादविरुध्य भारतस्य दृढं दृष्टिकोणं पुनः स्पष्टीकृतवान्। अमुनोक्तं यत् भारतं कस्यापि आतङ्कवादाक्रमणं न सहते, आक्रमणस्य प्रतिक्रियां दास्यति इति। भारतीय रिजर्व बैंकेन अद्य स्वीयं वार्षिकं प्रतिवेदनं प्रकाशितम्। रिजर्व बैंकेन ऐषमो वित्तवर्षे भारतस्य तीव्रतया समेधायमानार्थव्यवस्थायाः लक्ष्यं प्रवर्तितुम् अनुमानं प्रकटितम्। विनिर्माणस्य निर्माणस्य च विस्तारः भविष्यति, येन वृत्तीनाम् अध्यर्थनायां वृद्धिः भविष्यति। सममेव भारतीय रिजर्व बैंकः विनियमनं सरलीकर्तुं वित्तीयक्षेत्रं साइबर सुरक्षां च समेधितुं योजनां निर्माति। भारतीय ऋतुविज्ञान विभागेन अद्य पूर्वोत्तरराज्येषु तटीय दक्षिणान्तरिक कर्नाटक केरल माहे तमिलनाडु पुडुचेरी करैकल इत्येतेषु एकान्तस्थानेषु च अतिवृष्टेः पूर्वानुमानं कृतम्। आन्ध्रप्रदेश पूर्वमध्यप्रदेशे जम्मूकश्मीरे लद्दाखे बाल्टिस्ताने मुजफ्फराबादे पंजाबे राजस्थाने दिल्ल्यां च आगामि 2-3 दिवसेषु विद्युतोदनेन तीव्रवात्या च सह वज्रपातस्य च सम्भावना दृश्यते इति विभागेन अद्य पश्चिमराजस्थाने तरंगापस्य धूलिपूर्ण झञ्झावातस्य च सञ्चेतना प्रसारिता इति वार्ताः।